हिरण्यम् विन्देयम् गामश्वम् पुरुषारहम् अश्वपूर्वाङ्गतमद्याम् हस्तिनाद प्रबोधिनी श्रियम् देवीमुपह्वये श्रीर्महादेवीर्जुषताम् कांसोऽस्मिताम् हिरण्यप्राकाराम् मात्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसाज्वलन्तीम् श्रियम् लोके देवचुष्टामुदाराम् ताम् पद्मिनीम् शरणमहम् प्रपद्ये लक्ष्मीम् मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भाग्या अलक्ष्मीः उपैतुमाम् देव सह कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे शुक्तिपासामलाम् ज्येष्ठामलक्ष्मीम् नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्मृद मे गृहात् गन्धद्वाराम् दुरादर्शाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीगुम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः काममापूतिम् वाचः सत्यमशीमनि पशूनाम् रूपमन्नस्य मयि श्रीशयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपसृजन्तु स्निग्धानि चित्रीतवस मे गृहे निज देवी मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम्